Krishna Krishna Hare Hare, Hare Rama Rama Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Yes. So இன்னைக்கு வந்து நம்ம வந்து பிரணதி வந்து ரெக்கார்ட் பண்றேன்னா ஹரே கிருஷ்ணா. அவங்க ஷேர் பண்ண பண்ணுமா? Just share also sharing. Okay, Hare Krishna. இது வந்து நார்மலி L3க்கு நம்ம வந்து பிரணத்தி எடுக்கணும். This full Pranathi, L3ன்னு இல்லை, இது வந்து ஃபுல்லா இருக்கும். ஸோ யார் L1ல இருந்து யாராவது ஜாயின் பண்ணிருக்கீங்கன்னு don't get confuse. உங்களுக்கு வந்து இதுல இருந்து கொஞ்சம் வந்து சொல்லி கொடுத்துருப்பாங்க. ஓகே, இது இவ்வளவு பெருசா இருக்குல்ல, இதுல இருந்து கொஞ்சம் சொல்லி கொடுத்துருப்பா. ஸோ அந்த கொஞ்சம் வந்து நீங்க படிச்சுக்கலாம். பாக்கி உள்ளதும் படிச்சுனா ஒன்றும் தப்பு கிடையாது. பட் வேற இப்போ L2 L3ன்னு போகும்போது கொஞ்சம் எல்லாமே ஒன்னொன்னு எக்ஸ்ட்ரா ஆட் பண்ணி சொல்லி கொடுப்பாங்க. ஓகே, ஸோ இது வந்து நான் டோட்டலாவே நான் போட்டிருக்கேன். எவ்வளோ இருக்கு? ஆமாம், கரெக்ட். ஓகே, ஹரே கிருஷ்ணா. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் அஜ்ஞானதிமிராந்தஸ்ய ஞானாஞ்சனशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश। श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं। श्रीराधा कृष्णपदान् सहगणललिता श्रीविशाखान्वितांश। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्हिताय कृष्णाय गोविन्दाय नमो नमः। नमो महावदान्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्या नाम्ने गौरत्विषे नमः। गुरवे गौरचन्द्राय राधिकायै तदालये कृष्णाय कृष्णभक्ताय तद्भक्ताय नमो नमः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं श्रीगुरुं दीनतारणं श्रीचैतन्य ईश्वरं। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजङ्ग्रये। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरये। शृण्वतां स्वकथः कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो हि अभद्राणि विघ्नोति सुहृत्सताम्। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। पञ्चतत्त्वात्मकं कृष्णं। भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तशक्तिकम्। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।